पुराणगाथावली। अरिष्टनेमिः। पूर्वं कश्चित् राजा मृगयार्थम् अरण्यं गतवान्। बहुकालम् अटनानन्तरमपि एकः अपि प्राणी तस्य दृष्टिगोचरः न जातः। अन्ते एकः हरिणः महाराजेन दृष्टः। राजा तस्य उपरि बाणं प्रयुक्तवान्। तदा हन्ता इति मानवकण्ठध्वनिः श्रुतः। महाराजः आश्चर्येण ध्वनिम् अनुसृत्य धावितवान्। तत्र हरिणचर्मणा आवृतं कञ्चन मुनिकुमारं बाणाघातेन मरणावस्थाम् आपन्नं दृष्टवान् सः। अपराधेन भीतः महाराजः पलायनमेव उचितम् इति एकवारं चिन्तितवान्। किन्तु अनन्तरक्षणे विचारं परिवृत्य एतस्य मातापितरौ क्षमां प्रार्थनीयौ इति निश्चित्य ततः प्रस्थितवान्। समीपे एव नद्याः तीरे कश्चन कुटीरः आसीत्। कुटीरात् बहिः आगच्छन्तम् अरिष्टनेमि नामकं मुनिं नमस्कृत्य राजा पृष्टवान्, श्रीमन्, हरिणचर्मणा आवृतः मुनिकुमारः कोऽपि पर्वतसमीपं गतवान् आसीत् वा इति। आम्, सः मम पुत्रः एव, दर्भान् आनेतुं गतवान् सः इति उक्तवान् अरिष्टनेमिः। तदा एव दर्भान् गृहीत्वा मुनिकुमारः तत्र आगतवान्। एतत् दृष्ट्वा राजा आश्चर्येण मूकः अभवत्। क्षणकालानन्तरं सः उक्तवान्, मृगं मन्यमानः अहं भवतः पुत्रं बाणेन मारितवान्। मृतम् एतम् अहं स्वनेत्राभ्यां दृष्ट्वा आगतवान् अस्मि। सः एव कथं वा अत्र सजीवम् आगतवान् इति। राजन्, मम पुत्रं भवान् बाणेन मारितवान् इति तु सत्यमेव, किन्तु अस्मदीयाः प्राणाः भगवते अर्पिताः। अतः एतादृशैः मारणैः अस्माकं कापि हानिः नास्ति इति मन्दहासं प्रकटयन् उक्तवान् अरिष्टनेमिः।